सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। रवीन्द्रनाथटागोरवर्यः यदा नोबेल् प्रशस्तिं प्राप्नोत् तत्कालीना घटना एषा। नोबेल् प्रशस्तिदात्री संस्था रवीन्द्रनाथवर्यं तन्त्रीवार्तया असूचयत् यत् भवता गीताञ्जलिनिमित्तं साहित्यक्षेत्रीया नोबेल् प्रशस्तिः प्राप्ता अस्ति इति। रवीन्द्रनाथवर्यः एतां वार्तां श्रुत्वा सन्तोषं तु प्राप्तवान्, किन्तु ताम् अन्यान् श्रावयितुं कमपि उत्साहं न दर्शितवान्। ततः सप्ताहाभ्यन्तरे पत्रिकासु एषा वार्ता प्रकाशिता। ऐदं प्राथम्येन भारतीयेन प्राप्ता अत्युच्चप्रशस्तिः एषा इति वदन्त्यः पत्रिकाः रवीन्द्रनाथवर्यस्य प्रशंसां बहुधा कृतवत्यः। तस्मिन् काले रवीन्द्रनाथवर्यः शान्तिनिकेतने निवसति स्म। पत्रिकाद्वारा वार्तां ज्ञातवन्तः 500 जनाः शान्तिनिकेतनं गतवन्तः। अभिनन्दनसभा प्रवृत्ता। सभायां बहवः मधुरखाद्यानि वितीर्णानि। बङ्गालस्य वरपुत्रः, साहित्यक्षेत्रस्य ध्रुवनक्षत्रं, भारतमातुः कीर्तिहेतुः इत्यादिभिः वचनैः तस्य प्रशंसा बहुभिः कृता। जयघोषाः अपि बहुधा प्रवृत्ताः। रवीन्द्रनाथवर्येण सर्वमपि मन्दहासपूर्वकं स्वीकृतं। न अत्युत्साहः प्राप्तः, न वा नीरसप्रतिस्पन्दः दर्शितः। सर्वेषाम् अभिमानिनां निर्गमनस्य अनन्तरं कश्चन आप्तः तम् अपृच्छत्, महोदय, एतावन्तः जनाः आगत्य अभिनन्दनं कृतवन्तः, भवतः प्रशंसा बहुधा कृता, सर्वे महता सन्तोषेण आसन्, किन्तु भवान् तु स्थितप्रज्ञः इव व्यवहृतवान्। तेषाम् आगमनं निमित्तीकृत्य शान्तिनिकेतने विशेषभोजनं वा व्यवस्थापनीयम् आसीत्, आगतानां विशेषसत्कारः करणीयः आसीत् इति। तदा रवीन्द्रनाथवर्यः शान्ततया अवदत्, गीताञ्जलिपुस्तकं तु बहुभ्यः वर्षेभ्यः पूर्वमेव प्रकाशितम् आसीत्। अद्य आगतेषु कोऽपि तत् पुस्तकं न पठितवान् एव। तस्य वैशिष्ट्यमपि केनापि न अवगम्यते। एतादृशं पुस्तकं पठित्वा अवगत्य तत्रत्याः गुणः ग्रहीतव्याः इत्यत्रापि नास्ति आस्था कस्यापि। नोबेल् प्रशस्तिः प्राप्ता इति वार्तां पठित्वा श्रुत्वा च अभिनन्दनाय आगताः आसन्ते। वस्तुतः तेषाम् अभिनन्दनं किं कृत्यै अथवा किं कृतिकाराय, न उभयोः कृते अपि न। अभिनन्दनम् आसीत् नोबेल् पुरस्काराय। यद् अभिनन्दनं कृत्यै कृतिकाराय वा न स्यात्, तादृशेन अभिनन्दनेन कथं सन्तोषः प्राप्येत? शिष्टाचारपालनाय मया अभिनन्दनावसरे सुमुखता दर्शिता, तावदेव इति।